नमः अथ तृतीयः कर्मयोगः। अर्जुन उवाच, ज्यायसि चेत् कर्मणस्ते मता पुत्र नार्दन, तत् किं कर्मणि घोरे मा योजयसि केशव। व्यामिश्रेणे पाकेन बुद्धिमोहयसि मे, तदेकं वद निश्चित्य येन श्रेणुमापनुयाम्। उपानुवाच, लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नः, ज्ञानयोगेन साख्यानां कर्मयोगेन योगिनां। सकर्म नामनारम्भात् कृपार्यते न च सन्न्यसनादेव सिद्धिं समधिगच्छति, न हि कश्चित् क्षणमपि धातु कर्म कृत कार्यते वशः। कर्म सर्वप्रकृति दैर्गुणैः, कर्मेन्द्रियाणि संयम्य आस्ति मनसा स्मरणं। मूढात्मा विद्याचारस उच्यते, यस्मिन् इन्द्रियाणि मनसि कर्मयोगम् असक्त Thank you.